दशकं 76 उद्धवदूत्यम् गत्वा सान्दीपनिमत चतुष्षष्टि मात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनादावृतं दक्षिणार्थम् दत्त्वा तस्मै निजपुरमगाः नादयन् पाञ्चजन्यम् स्मृत्वा पशुपसुदृशः प्रेमभारप्रनुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोरुद्धवं तम् किञ्चामुष्मै परमसुहृदे भक्तवर्याय तासाम् भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रतिममपि शूनं गोकुलं प्राप्य सायं त्वद्वाताभिः बहुसरमयामासनन्दं यशोदाम् प्रातर्दृष्ट्वा मणिमयरथं शङ्किता पङ्कजाक्षः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्या समीयुः दृष्ट्वा चैनं त्वदुपमलसा द्वेषभूषाभिरामं स्मृत्वा तव विलसितान् उच्चकैस्तानि रुद्वालापा कथमपि पुनर्गद्गतां वाचमूचुः सौजन्यादि निजपरपिदाम् अप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन वासौ कान्तो नगरसुदृशां हा हरे नाथपायाः आश्लेषाणाम् अमृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तका वा रासक्रीडा लुलितललितं विश्लतत्केशपाशं मन्दोद्भिन्न श्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्दे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादात् भुवनमदन त्वत्प्रियास्त्वां विलेपुः एवं प्रायैर्विवशवचनैः आकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् सोतविज्ञानगर्भैः भूयस्ताभिः मुदितमतिभिः त्वन्मयैर्भिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मिथ सैव चोत्स्वापलापाः चेष्टा प्रायः त्वदनुकृतयः त्वत्पदं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयम् राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जने माम् इत्थं वादैः अरमयदयं त्वत्प्रियामुत्पलाक्षी येष्यामिद्रागनुपगमनं केवलं कार्यभाराद् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वस्यात् इति तव गिरा सोकरो निर्व्यतास्ताः एवं भक्ति सकलभुवने निक्षिता न श्रुता वा किं शास्त्रौगे किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलादुद्धवं तं हृष्ट्वा हृष्टो गुरुपुरपते पाहि माम् आमयोगात् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन्नमस्ते। दशकं 77 जरासन्ध
सैरन्द्र्यास्तदनु चिरं स्वरातुराया यातो भूसुललितमुद्दवेन सार्धम् आवासं तदुपगमोत्सवं सदैव ध्यायन्त्या प्रतिदिनवाससज्जिकायाः उपगते त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकं प्रपयोदरां विविधमाननमाददतीं मुदा रहसितां रमयां च कृषे सुखम् पृष्टावरं पुररससावृणो द्वारकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यम् अस्त्विति वदेद्भुत एव कामम् सामीप्यम् अस्त्वनिशमीत्यपि न ब्रवीत् किम् ततो भवान् देवनिशासु कासुचित् मृगीदृशं तां निवृतं विनोदयन् अदातुपश्लोकगीतिश्रुतं सुतं स नारदात् सा त्वततन्त्रविद्वभौ अक्रूरमन्दिरमिथोत बलोद्भवाभ्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन येनं विसृज्य विपिनागत पाण्डवेय वृत्तं विवेदित तथा धृतराष्ट्रचेष्टाम् विघाताज्जामातुः परमसुहृदो भोजनपतेः जरासन्धेरुन्दनवदिरुषान् धेतमधुराम् रताद्यैर्यौलब्धैः कतिपयबलस्त्वं बलयुतः त्रयोविंशत्यक्षौहिणी तदुपनीतं समकृताः बद्धं बलादय बलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोचितैनं निःशेष दिग्जय समाकृत विश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवांस्तदानीम् भग्नः सलग्नहृदयोऽपि नृपै प्रणुन्नो युद्धं त्वया व्यदित षोडश कृत्वा एवम् अक्षौहिणी शिव शिवास्य जगन्त विष्णु सम्भूय सैकनवति त्रिशतं तदानीम् अष्टादशेस्य समरे समुपेयुषि त्वं दृष्ट्वा पुरोतयमनं यमनत्रिकोट्या त्वष्ट्राविदाप्य परमाशु पयोधि मध्ये तत्रातयोगबलत स्वजनाननैषीः पत्न्यां त्वं पद्ममाली चकित इव पुरा निर्गतो धावमानो म्लेच्छेषेणानुयातो वद सुकृतविहीनेन शैलेन्यलैषीः सुप्तेनाङ्ग्राहतेन द्रुतमदमुचुकुन्देन भस्मीकृतेऽस्मिन् उपायास्मै गुहान्तः सुललितवपुषा तस्तिषे भक्तिभाजे ऐक्ष्वाकोऽहं विरक्तोऽखिल नृपसुखे त्वत्प्रसादैककाङ्क्षी हा देवेति स्तुवन्तं वरविततिषुतं निःस्पृहं वीक्ष्य हृष्यन् मुक्तेस्तुल्यां च भक्तिं धृतसकलमलां मोक्षमाप्याशु दत्त्वा कार्यं हिंसा विशुद्ध्वैः तप इति च तदा प्रातलोकप्रतीत्यै तदनु मथुरां गत्वा हत्वा च यवनाकृताम् मगधपतिना मार्गे सैन्यै पुरेव निवारितः चरमविजयं दर्पा यास्मै प्रदाय प्रलायितो जलदिनगरीं यातो पातालयेश्वर पाहि माम् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन्नमस्ते। दशकं 78 बलराम विवाहम् त्रिदशवर्तकिवर्तित कौशलं त्रिदश दत्त समस्त विभूतिमत् जलधिमत्यगतं त्वमभूषयो नवपुरं वपुरञ्चितरोचिषा ददुषिरेव तभूभृतिरेवतीं हलभृते तनयां विदिशासनात् महितमुत्सव घोषमपूपुष समुदितैर्मुदितैः सह यादवैः अथ विदर्भसुतां खलु रुक्मिणी प्रणयिनीं त्वयि देव सहोदर स्वयमदित्सत चेदि महीभुजे स्वतमसा तमसाधुमुपाश्रयन्
चिरधृतप्रणया त्वयि बालिका सपदि काङ्क्षितभङ्गसमाकुला तव निवेदयितुं द्विजमादिशत् स्वकदनं कदनङ्गविनिर्मितम् द्विजसुतोऽपि चतुर्णमुपाययौ तव पुरं हि दुराशदुरासदं मदमवाप च सादरपूजितः स भवतापकृता स्वयम् स च भवन्तमवोचत कुण्डिने नृपसुता खलु राजति रुक्मिणी त्वयि समुत्सुकया निजधीरता रहितया हितया प्रहितोऽस्म्यहम् तव कृतास्मि पुरैव गुणैरहं हरति मां किल चेदि नृपोऽधुना अयि कृपालय पालय मामिति प्रजगते जगदेकपते दया अशरणां यदि मा त्वमुपेक्षसे सपदि जीवितमेव जहाम्यहम् इति गिरासुतनोरतनोद्भृशं सुहृदयं हृदयं तव कातरम् अकथयस्त्वमकैनमये सखे तदधिका मम मन्मथवेदना नृपसमक्षमुपेत्य हराम्यहं तदयितां दयितामसि ते क्षणाम् समुदितेन च तेन समं तदा रथगतो लघुकुण्डिनमेहिमान् उरुमरुत्पुरनायक मे भवान् वितनुतां तनुतां निखिलापदाम्। दशकं 79 रुक्मिणी विवाहम्। बलसमेत बलानुगतो भवान् पुरमकाहत भीष्मकमानितः द्विजसुतं त्वदुपागमवादिनं धृतरसा तरसा प्रणनामसा भुवनकान्तमवेक्ष्य भवद्वपुः नृपसुतस्य निशम्य च चेष्टितं विपुलखेदजुषां पुरवासिनां सरुदितैरुदितैरगमन्निशा तदनुवन्दितुमिन्दुमुखी शिवा विहितमङ्गलभूषणभासुरा निरगमद्भवदर्पितजीविता स्वपुरतः पुरतः सुभटावृता कुलवधूभिरुपेत्य कुमारिका गिरिसुतां परिपूज्य च सादरं मुहुरजा च तत्पदपङ्कजे निपतिता पतितां तव केवलम् समवलोक कुतूहल संकुले नृपकुले निभृतं त्वयि च स्थिते नृपसुतानिरगा गिरिजालयात् सुरुचिरं रुचिरं चितदिङ्मुखा भुवनमोहनरूपरुचा तदा विवशिता किल राजकदम्बया त्वमपि देव कटाक्ष विमोक्षणैः प्रमदयामदयां च कृषे मनाक् क्वनुगमिष्यसि चन्द्रमुखीतितां सरसमेत्य करेण हरन् क्षणात् अमदिरोप्य रतं त्वमपाकृता भुवि ततो विततो निनदो द्विषाम् क्वनुगतः पशुपाल इति कृदरणाय दुभिश्चचिता नृपा न तु भवानुदचाल्यत तैरहो पिशुनकैरिव केसरी तदनु रुक्मिणमागतमाहवे वदमुपेक्ष्य निबध्य विरूपयन् हृदमदं परिमुच्य बलोतिभिः पुरमया रमया सह कान्तया नवसमागमलज्जितमानसां प्रणयकौतुकजृम्भितमन्मथाम् अरमयः खलु नाथ यथा सुखं रहसितां हसितां शूलसन्मुखीम् विविधनल्पभिरेव महर्निशं प्रमदमाकलयन् पुनरेकदा ऋजुमथे किल वक्रगिरा भवान् वरतनोरतनोदतिलोलताम् तदधिकैरतलालन कौशलैः प्रणयिनीमधिकं सुखयन्निमाम् अयि मुकुन्द भवच्चरितानि नः प्रगदतां गदतान्तिमपाकुरु गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन्नमस्ते। दशकं 80 स्यमन्तक उपाख्यानम्। सत्राजितस्त्वमतलुप्तवदर्कलब्धं दिव्यं स्यमन्तकमणिं भगवन्नयाचीः तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयि रतां चलतो विवोढुम् अदत्तं तं तुभ्यं
मणिवरमनेनाल्पमनसा प्रसेनस्तत्प्रता गलभुवि वहन् पापमृगयाम् अहन्येनं सिंहो मणिमहसि मां सप्रभवशात् कपीन्द्रस्थं हत्वा मणिमपि च बालाय ददिवान् शशंसु सत्राजित् किरमनुजनास्त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमपि गतो भूकपिगुहाम् भवन्तम् अवितर्कयन्नतिवया स्वयं जाम्भवान् मुकुन्द शरणम् इमां कैहरोतुमित्यालपन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरंस्तव समर्चनं व्यदितभक्तचूडामणि बुद्ध्वा ततेन दत्तां नवरमणीं वरमणीं च परिगृह्णन् अनुगृह्णनमुमागाः सपदि च सत्राजिते मणिं प्रदाः तदनु सकलु व्रीला लोलो विलोल विलोचना दुहितरमहोधीमान् भामां गिरैव परार्पिताम् अधिकमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनस्तस्यै वादान्मणिं गहनाशयः व्रीलाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाह कथयात कुरून् प्रयाते हि गान्धिनेय कृतवर्म गिरा निपात्य सत्राजितं शतदनु मणिमाजहार शोकात् कुरूनुपगताम् अवलोक्य कान्तां हत्वा द्रुतं शतदनुं समहर्षयस्तां रत्ने शशङ्क इव मैथिलगेहमेत्य रामो गदां समशिशिक्षतदार्तराष्ट्रम् अक्रूर एष भगवन् भवदिच्छयैव सत्राजितकुचरितस्य युयोजहिंसाम् अक्रूरतो मणिमना कृतवान् पुनस्त्वं तस्यैव भूतिमुपदातुमिति ब्रुवन्ति भक्तस्त्वयि स्थिरतरः स हि गान्धिनेय तस्यैव कापतमति कथमेष जाता विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव यातं भयेन कृतवर्मयुतं पुनस्तम् आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतदरे विनिधाय तुष्यन् भामाकुचातशयन पवनेशपायाः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।